वो श्रीमान वेंकटनाथार्य है कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तां सदा हृदि ज्ञानानंदमयं देवं निर्मलस्फटिकाकृतिं आधारं सर्वविद्यानां हयग्रीवं उपास्महे ज्ञानानंदमयं देवं निर्मलस्फटिकाकृतिं आधारं सर्वविद्यानां हयग्रीवं उपास्महे स्वतःसिद्धं शुद्धस्फटिकमणिभूभृत्प्रतिभटं सुधासद्रीचीभिहित्युतिभिरवताधत्त्रिभुवनम् अनन्तैश्रय्यन्तैरनुविहितहेषा हलहलम् हताशेषावध्यं हयवदनमीढीमहिमहः समाहारसाम्नां प्रतिपदमृचां धामयजुषां लयप्रत्यूहानां लहरिविततिर्भोदजलधेः कथातर्पक्षुप्यत्कथककुलकोलाहलभवं हरद्वन्दध्वान्तं हयवदनहेषा हलहलः प्राची सन्ध्या काचिदन्तर्निशायाः प्रज्ञाधृष्टेरञ्जनश्रीरपूर्वा वक्त्री वेदान् भातुमेवाजिवक्त्रा वागीशाख्या वासुदेवस्य मूर्तिः विशुद्धविज्ञानघनस्वरूपं विज्ञानविश्राणनबद्धदीक्ष्यं दयानिधिं देहभृतां शरण्यं देवं हयग्रीवं अहं प्रपद्ये विशुद्ध विज्ञान घनस्वरूपं विज्ञान विश्राणनबद्ध दीक्षं दयानिधिं देहभृतां शरण्यं देवं हयग्रीवं अहं प्रपद्ये अपौरुषेयेदपि वाक् प्रपञ्चैः अद्यापि ते भूतिमदृष्टपारां स्तुवन्नहं मुग्धयिति त्वयैव कारुण्यतो नाथ कटाक्षणीयः दाक्षिण्यरम्या गिरिशस्य मूर्तिः देवी सरोजासनधर्मपत्नी व्यासादयोऽपि व्यपदेश्य वाचः स्फुरन्ति सर्वे तव शक्तिलेशैः मन्दोपविश्यन्नियतं विरिञ्चो वाचां निधे वञ्चितभागधेयः दैत्यापनीतान् दययैव भूयोऽपि अध्यापयिष्यो निगमान्न चेत्त्वम् वितर्कढोलां व्यवधूय सत्त्वे बृहस्पतिं वर्तयसे यतस्त्वं तेनैव देवत्रिदशेश्वराणां अस्पृष्टढोलायितमाधिराज्यम् अग्नौ समिद्धार्चिषि सप्ततन्तोः आतस्तिवान्मन्त्रमयं शरीरम् अकण्ठसारैर्हविषां प्रदानैः आप्यायनं व्योम सदां विधत्से यन्मूलमीधृक्प्रतिभादितत्वं या मूलमाम्नाय महाद्रुमाणां तत्त्वेन जानन्ति विशुद्धसत्त्वाः त्वामक्षरामक्षरमातृकां ते अव्याकृताद्व्याकृतवानसि त्वं नामानि रूपाणि च यानि पूर्वं शंसन्ति तेषां चरमां प्रतिष्ठां वागीश्वरत्वां त्वदुपज्ञवाचः
मुग्धेन्दु निष्यन्द विलोभनीयां मूर्तिं तवानंत सुधा प्रसूतिं विपश्चितश्चेतसि भावयन्ते वेलामुदारामिव दुग्धसिन्धो मनोगतं पश्यति यस्सदा त्वां मनीषिणां मानसराजहंसम् स्वयं पुरो भाव विवाद भाजः किं कुर्वते तस्य गिरो यथार्हम् अपिक्षणार्धं कलयन्ति ये त्वां आप्लावयन्तं विषधैर्मयूखैः वाचां प्रवाहैरनिवारितैस्ते मन्दाकिनीं मन्दयितुं क्षमन्ते स्वामिन् भवद्ध्यानसुधाभिषेकात् वहन्ति धन्या पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अङ्केष्विवानन्दतुमङ्कुरन्तम् स्वामिन् प्रतीचा हृदयेन धन्याः त्वद्ध्यानचन्द्रोदयवर्धमानम् अमान्तमानन्दपयोधिमन्तः भयोभिरक्ष्णां परिवाहयन्ति स्वैरानुभावास्त्वदधीनभावाः समृद्धवीर्यास्त्वदनुग्रहेण विपश्चितोनाथ तरन्ति माया वैहारिकी मोहनपिञ्चिकां ते प्राग्निर्मितानां तपसां विपाकाः प्रत्यग्रनिःश्रेयससम्पदो मे समेधिशीरंस्तव पादपद्मे सङ्कल्पचिन्तामणयप्रणामाः विलुप्तमूर्धन्यलिपिक्रमाणां सुरेन्द्रचूडापदलालितानां त्वदङ्घ्रिराजीव रजकणानां भूयान् प्रसादो मयिनाथ भूयात् परिस्फुरन्नूपुरचित्रभानु प्रकाशनिद्धूततमोऽनुषङ्गां पदद्वयीं ते परिचिन्महेन्तः प्रबोधराजीव विभादसन्ध्या त्वत्किङ्करालङ्करणोचितानां त्वयैव कल्पान्तरपालितानां मञ्जूप्रणादं मणिनूपुरं ते मञ्जूषिकां वेदगिरां प्रतिमः सञ्चिन्तयामि प्रतिभातशास्थान् सन्दुक्षयन्तं समयप्रदीपान् विज्ञानकल्पद्रुमपल्लवाभं व्याख्यानमुद्रामधुरं करं ते चित्ते करोमि स्फुरिताक्षमालं सव्येतरं नाथकरं त्वदीयं ज्ञानामृतोदञ्चनलं पटानां लीलाघटीयन्त्रमिवाश्रितानां प्रबोधसिन्धोररुणैः प्रकाशैः प्रवालसङ्गातं इव उद्वहन्तं विभावये देव सपुस्तकं ते वामं करं दक्षिणमाश्रितानां तमांसि भित्त्वा विशदैर्मयूखैः सम्प्रीणयन्तं विदुषश्च कोरान् निशामये त्वां नवपुण्डरीके शरद्घने चन्द्रमिव स्फुरन्तम् दिशन्तु मे देव सदा त्वदीयाः दयातरङ्गानुचरा कटाक्षाः श्रोत्रेषु पुंसामृतं शरन्ती सरस्वतीं संश्रितकामधेनुम्
विशेष वित्पारिषदेषु नाथ विदग्ध गोष्ठी समरांगणेषु जिगीषतो मे कवितार्किकेन्द्रान् जिह्वाग्रसिंहासनमभ्युपेयाः विशेष वित्पारिषदेषु नाथ विदग्ध गोष्ठी समरांगणेषु जिगीषतो मे कवितार्किकेन्द्रान् जिह्वाग्रसिंहासनमभ्युपेयाः त्वां चिन्तयन् त्वन्मयतां प्रपन्नः द्वामुद्गृणन् शब्दमयेन धाम्ना स्वामिन् समाजेषु समेधिषीय स्वच्छन्दवादाहवबद्धशूरः नानाविधानामगतिकलानां न चापि तीर्थेषु कृतावतारः ध्रुवं तवानाथ परिग्रहायाः नवं नवं पात्रमहं दयायाः अकम्पनीयान्यपनीतिभेदैः अलङ्कृशीरन् हृदयं मदीयम् शंका कलंकापगमोज्वलानि तत्वानि संयंचि तव प्रसादात् व्याख्या मुद्रां करसरसिजैः पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः वागर्थसिद्धिहेतोः पठतः यग्रीवसंस्तुतिं भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचितामेता वागर्थसिद्धिहेतोः पठतः यग्रीवसंस्तुतिं भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचितामेता कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः इति श्री हयग्रीवस्तोत्रं संपूर्णम्।